ब्रह्मकृत श्री सूर्यस्तुति। ब्रह्मोवाच आदिदेवोऽसि देवानामैश्वर्यार्चत्वमीश्वरः आदिकर्तासि भूतानां देवदेवो दिवाकरः जीवनः सर्वभूतानां देवगन्धर्वरक्षसां मुनिकिन्नरसिद्धानां तथैवोरगपक्षिणां त्वं ब्रह्मा त्वं महादेवस्त्वं विष्णुस्त्वं प्रजापतिः वायुरिन्द्रश्च सोमश्च विवस्वान् वरुणस्तथा त्वं कालः सृष्टिकर्ता च हर्ता भर्ता तथा प्रभुः सरितः सागरः शैला विद्युदिन्द्रधनुंषि च प्रलयः प्रभवश्चैव व्यक्ताव्यक्तः सनातनः ईश्वरात् परतो विद्या विद्यायाः परतः शिवा शिवात् परतरो देवस्त्वमेव परमेश्वरः सर्वतः पाणिपादान्तः सर्वतोक्षिशिरोमुखः सहस्रांशु सहस्रास्य सहस्रचरणे क्षणः भूतादिभूर्भुवः स्वच्छमः सत्यं तपोजनः प्रदीप्तं दीपनं दिव्यं सर्वलोकप्रकाशकम् दुर्निरीक्ष्यं सुरेन्द्राणां यद्रूपं तस्य ते नमः सुरसिद्धगणैर्जुष्टं भृग्वत्त्रिपुलहादिभिः स्तुतस्य परमव्यक्तं यद्रूपं तस्य ते नमः वेद्यं वेदविदां नित्यं सर्वज्ञानसमन्वितं सर्वदेवादिदेवस्य यद्रूपं तस्य ते नमः विश्वकृद्विश्वभूतं च वैश्वानरसुरार्चितं विश्वस्थितमवेद्यं च यद्रूपं तस्य ते नमः परं यज्ञात् परं वेदात् परं लोकात् परं दिवः परमात्मेत्यभिख्यातं यद्रूपं तस्य ते नमः अविज्ञेयमनालक्ष्य मध्यानगतमव्ययम् अनादिनिधनं चैव यद्रूपं तस्य ते नमः नमो नमः कारणकारणाय नमो नमः पापविमोचनाय नमो नमस्तेदिति वन्दिताय नमो नमो रोगविनाशनाय नमो नमः सर्ववरप्रदाय नमो नमः सर्वसुखप्रदाय नमो नमः सर्वधनप्रदाय नमो नमः सर्वमतिप्रदाय इति श्री ब्रह्मपुराणे 31 ब्रह्मकृत श्री सूर्यस्तुतिः।